ॐ श्रीगुरु नमः हरिः ॐ देवे रायमनन्ददेवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रे शमो ध्यन्दुहाना यद्वादन्त्यविचेतनानि राष्ट्रीदेवानाम निशसादमुन्द्रान्दुदुरे पयागुंसि क्व स्विः परमञ्च कामा अनन्तानन्तादधिनिर्मिता महीं एकामां द्विपदामुं षर्पदा च वाचं देवा उपजीवन्ति विश्वेः वाचं देवा उपजीवन्ति विश्वेः वाचं गन्धर्वाः पशवो मनुष्याः वाचे वाचेमा विश्वा भुवनानि साघं सपञ्चषकामिन्द्रपत्नी क्वाक्षरं व्रतमजाहृतस्य वेदानां मातामृतस्य नाविः श्राणो दुर्वाणोपयज्ञमागाहात् भवन्ति देवे सुभवा

and okay.